दशमस्कन्धः अथ पञ्चषष्टितमोऽध्यायः। श्रीरागं कल्याणी। श्रीशुक उवाच बलभद्रकुरुश्रेष्ठ भगवानदमास्तितः सुहृद्दिक्षुः उत्कण्ठः प्रययो नन्दगोकुलं परिष्वक्तशिर उत्कण्ठैः गोपैर्गोपीभिरेव च रामः अभिवाद्य पितरौ आशीर्भिः अभिनन्दितः चिरं नः पाहिदाशार्ग सानुजो जगदीश्वरः इत्यारोप्य कमालिङ्ग्य नेत्रैः शिशि चतुर्जलैः गोपवृद्धां सवितवित् यविष्टैः अभिवन्दितः यथा वयो यथा सख्यं यथा सम्बन्धमात्मनः समुपेत्यात गोपालान् हास्य हस्तग्रहादिभिः विश्रान्तं सुखमासीनं पप्रच्युः पर्युपागताः पृष्टाः चानामयं स्वेषु प्रेम गद्गदया गिरा कृष्णे कमलपत्राक्षे सन्न्यस्ता अखिल राधसः कच्चिन्नो बान्धवा राम सर्वे कुशलमासते क्वचिच्च स्मरदनो राम यूयं दारसुतान्विताः दृष्ट्या कंसोहदः पापो दृष्ट्या मुक्ताः सुहृज्जनाः निगत्य निर्जित्य रिपून् दृष्ट्या दुर्गं समाश्रिताः गोप्यो वसन्त्यः पप्रच्छु राम सन्दर्शनादृताः कच्चिदास्ते सुखं पृष्टः पुरस्त्रीजनवल्लभः कच्चित् परति वा बन्धून् पितरं मातरं च तः अप्यसौ मातरं द्रष्टुं सकृदप्यागमिष्यते अपि वा स्मरते अस्माकम् अनुसेवा महाभुजः मातरं पितरं भ्रातॄन् पतीन् पुत्रान् स्वश्रीरपि यदर्थे जमिह जहिमदाशार्गं दुस्त्यजान् स्वजनायान् प्रभो तान् सद्य परित्यज्य गतः सञ्छिन्न सौहृदः कथं नु तादृशं स्त्रीभिः न श्रद्धीयेत भाषितं कथं नु गृह्णन्ति अनवस्थितात्मनो वच कृतज्ञस्य बुधा पुरस्त्रियः गृह्णन्ति वै चित्रकथस्य सुन्दरस्मितावलोको श्वसिता स्मरातुराः किं नस्तत्कथया गोप्यः कथा कथयता पराः याति अस्माभिः विना कालो यदि तस्य तथैव नः इति प्रहसितं शौरेः जल्पितं चारुवीक्षितं गतिं प्रेम परिष्पङ्गं स्मरन्त्योरुर्दुस्त्रियः सङ्कर्षणस्ताः कृष्णस्य सन्देशैः हृदयङ्गमैः सान्त्वयामास भगवान् नाना अनुनयकोविदः द्वौ मासौ तत्र चावाचीन् मधुं माधवमेव च रामः क्षपासु भगवान् गोपीनामृतिमावहन् पूर्णचन्द्रकलामृष्टे कौमुदी गन्धवायुना यमुनोपवने रीमे सेविते स्त्रीगणैर्वृतः वरुणः प्रेषिता देवी वारुणी वृक्षकोटरात् पतन्ति तद्वनं सर्वं स्वगन्धेनाद्यवसायत् तं गन्धं मधुधाराया वायुनोपहृतं बलः आग्रायोपगतस्तत्र ललनाभिः समं पुबौ उपगीयमानचरितो वनिताभिः हलायुधः वनेषु व्यसरक्षीभो मदविक्वललोचनः स्रग्वी एककुण्डलो मत्तो वैजयन्त्या च मालया बिभ्रत्स्मितमुखोजं स्वेदप्रालेय भूषितं साजुघावयमुनां जलक्रीडार्थमीश्वरः निजं वाक्यमनादृत्य मत्तैत्यापगां बलः अनागतामलाग्रेण कुपितः विचकर्षः पापे त्वं मामवज्ञाय यन्नायासि मया हुताय नेष्ये त्वां लाङ्गलाग्रेण शतता कामचारिणीमेवं निर्भत्सिता भीता यमुना यदुनन्दनम् उवाच चकिता वाचं पतिता पादयो नृप राम राम महाबाहो न जाने तव किविक्रमम् यस्यैक अंशेन विधृता जगति जगतः पते परं भावं भगवतो भगवन्मामजानति मोक्तुमर्हसि विश्वात्पन्न प्रपन्ना भक्तवत्सल ततो विमुञ्चत्यमुनां याचितो भगवान् बलः विजगाह जलं स्त्रीभिः करेणुभिः वेबराट कामं विगत्य सलिलात् उत्तीर्णायासिताम्बरे भूषणानि महार्घाणि ददो कान्तिः शुभां सृजम् पसित्वा वासति नीले माला मामुच्य काञ्चनी रेजे स्फलङ्कृतो लिप्तो माहेन्द्रैव वारणः अद्याभिदृश्यते राजन् यमुना कृष्णवर्त्मना बालस्य अनन्तवीर्यस्य वीर्यं सृजयति बहि एवं सर्वाणि शायाता एकेव रमतु व्रजे रामस्य क्षिप्तचित्तस्य माधुर्यैः व्रजयोषिता इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे बलदेव विजये यमुनाकर्षणं नाम पञ्चषष्टितमोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।